दशमस्कन्धः अथ षडशीतितमोऽध्यायः 86th chapter। राजोवाच ब्रह्मन् वेदितुमिच्छामः सुसारं रामकृष्णयोः यतोपयेमे विजयो यास्ममासीत् पितामही। श्रीशुक उवाच अर्जुनः तीर्थयात्राया पर्यटन्नवनीं प्रभुः ततः प्रभासम् अशृणोत् मातुलेयीं स आत्मनः। दुर्योधनाय रामस्तां दास्यतीति न च परे। तल्लिप्सुः स यतिर्भूत्वा त्रिदण्डी द्वारकामगात्। तत्र वै वार्षिकान् मासान् अवासीत् स्वार्थसाधकः। पौरैः सभाजितो भीक्ष्णम् रामेणाजानता च सः। एकदा गृहमानीय आतिथ्येन निमन्त्र्यतम्। श्रद्धयोपहृतम् भैक्ष्यम् बलेन बुभुजे किल। तोपश्यत्तत्र महतीं कन्या वीरमनोहरा। प्रीत्युत्फुल्ले क्षणस्तस्या भावक्षुब्धं मनोदधे।
स्थापितं शकमे वीक्ष्य नारीणां हृदयङ्गमम् हसन्ति व्रीडितापाङ्गी तन्यस्तहृदये क्षणा तां परं समनुध्यायन्नन्तरं प्रेप्सुरर्जुनः न लेभेशं भ्रमच्चित्तः कामेन अतिबलीयसा महत्यां देवयात्रायां रतस्तां दुर्गनिर्गताम् जहारानुमतः पित्रोः कृष्णस्य च महारथः रतस्थोदनुराधाय शूरांश्चारुन्धतो भदा भटान् दिद्राव्य क्रोशतां स्वानां स्वभागं मृगराडिव तच्छ्रुत्वा क्षुभितो रामः पर्वणीव महार्णवः गृहीतपादः कृष्णेन सुहृद्भिः छन्वशाम्यत राहिणोत्पारिवर्गाणि वरवध्वोर्मुदा बलः महादनोपस्करे भरताश्वनरयोषितः श्रीशुक उवाच कृष्णस्याति द्विजश्रेष्ठः सुतदेव इति श्रुतः कृष्णैकभक्त्या पूर्णार्थः शान्तः कविरलम्पटः
स उवास विदेहेषु मिथिलायां गृहाश्रमे अनीहया गताहार्य निर्वर्तित निजक्रियः यात्रा मात्रं तु अहरहः दैवादुपनमत्युत नाधिकं तावता तुष्टः क्रियाश्चक्रे यथोचिताः तथा तद्राष्ट्रपालोऽङ्ग बहुलाश्व इति श्रुतः मैथिलो निरहं मान उभावप्यच्युतः प्रियो तयोः प्रसन्नो भगवान् दारुकेनाहृतं रथम् आरुह्य साकं मुनिभिः विदेहान् प्रययौ प्रभुः नारदो वामदेवोत्रिः कृष्णो रामोऽसितो रुणिः अहं बृहस्पतिः कन्वो मैत्रेयः च्यवनादयः तत्र तत्र तमायान्तं पौराजानपदा नृप उपतस्तुः सार्ग्यहस्ताग्रहे सूर्यमिवोदितम् आनर्तदन्व कुरुजाङ्गल लङ्कमत्स्य पाञ्चाल कुन्ति मधुकेकय कोसलार्णाः अन्ये च तन्मुख सरोजमुदारहास सुस्निग्धे क्षणं नृपपपुर् ऋषिभिर्नृणार्यः
अन्ये श्रीहरये नमः।